असीतांगो विशालाक्षो मार्तंडो मोदकप्रियः स्वच्छंदो विघ्नसंतुष्टः खेचरः सचराचरः रुरुश्चिक्रोडद्रष्टश्च तथैव च जटाधरः विश्वरूपो विरूपाक्षो नानारूपधरः परः वज्रहस्तो महाकायश्चण्डश्च प्रलयान्तकः भूमिकम्पो नीलकण्ठो विष्णुश्च कुलपालकः मुण्डमालः कामबालः क्रोधो वै पिङ्गलेक्षणः उग्ररूपो धरापालः कुटिलो मन्त्रनायकः रुद्रपितामहाख्यश्च व्युन्मतो बटुकनायकः शङ्करो भूतवेतालस्त्री नेतस्त्रीपुरान्तकः वरदः पर्वतावासः कपालः शशिभूषणः हस्तिचर्माम्बरंधरो योगिशो ब्रह्मराक्षसः सर्वज्ञः सर्वदेवेशः सर्वभूतहृदि स्थितः भीषणाख्यो भयहरः सर्वज्ञाख्यस्तथैव च कालाग्निश्च महारौद्रो दक्षिणो मुखरो स्थिरः संहारश्चातिरिक्तांगः कालाग्निश्च प्रियंकरः घोरनादो विशालाक्षो योगिशो दक्ष संस्थितः चतुष्षष्टिरूप दृग्देवो भैरवः स सदावतुः असीतांगो विशालाक्षो मार्तंडो मोदकप्रियः स्वच्छंदो विघ्नसंतुष्टः खेचरः सचराचरः रुरुश्चिक्रोडद्रष्टश्च तथैव च जटाधरः विश्वरूपो विरूपाक्षो नानारूपधरः परः वज्रहस्तो महाकायश्चण्डश्च प्रलयान्तकः भूमिकम्पो नीलकण्ठो विष्णुश्च कुलपालकः मुण्डमालः कामबालः क्रोधो वै पिङ्गलेक्षणः उग्ररूपो धरापालः कुटिलो मन्त्रनायकः रुद्रपितामहाख्यश्च व्युन्मतो बटुकनायकः शङ्करो भूतवेतालस्त्री नेतस्त्रीपुरान्तकः वरदः पर्वतावासः कपालः शशिभूषणः हस्तिचर्माम्बरंधरो योगिशो ब्रह्मराक्षसः सर्वज्ञः सर्वदेवेशः सर्वभूतहृदि स्थितः भीषणाख्यो भयहरः सर्वज्ञाख्यस्तथैव च कालाग्निश्च महारौद्रो दक्षिणो मुखरो स्थिरः संहारश्चातिरिक्तांगः कालाग्निश्च प्रियंकरः घोरनादो विशालाक्षो योगिशो दक्ष संस्थितः चतुष्षष्टिरूप दृग्देवो भैरवः स सदावतुः असीतांगो विशालाक्षो मार्तंडो मोदकप्रियः स्वच्छंदो विघ्नसंतुष्टः खेचरः सचराचरः रुरुश्चिक्रोडद्रष्टश्च तथैव च जटाधरः विश्वरूपो विरूपाक्षो नानारूपधरः परः वज्रहस्तो महाकायश्चण्डश्च प्रलयान्तकः भूमिकम्पो नीलकण्ठो विष्णुश्च कुलपालकः मुण्डमालः कामबालः क्रोधो वै पिङ्गलेक्षणः उग्ररूपो धरापालः कुटिलो मन्त्रनायकः रुद्रपितामहाख्यश्च व्युन्मतो बटुकनायकः शङ्करो भूतवेतालस्त्री नेतस्त्रीपुरान्तकः वरदः पर्वतावासः कपालः शशिभूषणः हस्तिचर्माम्बरंधरो योगिशो ब्रह्मराक्षसः सर्वज्ञः सर्वदेवेशः सर्वभूतहृदि स्थितः भीषणाख्यो भयहरः सर्वज्ञाख्यस्तथैव च कालाग्निश्च महारौद्रो दक्षिणो मुखरो स्थिरः संहारश्चातिरिक्तांगः कालाग्निश्च प्रियंकरः घोरनादो विशालाक्षो योगिशो दक्ष संस्थितः चतुष्षष्टिरूप दृग्देवो भैरवः स सदावतुः असीतांगो विशालाक्षो मार्तंडो मोदकप्रियः स्वच्छंदो विघ्नसंतुष्टः खेचरः सचराचरः रुरुश्चिक्रोडद्रष्टश्च तथैव च जटाधरः विश्वरूपो विरूपाक्षो नानारूपधरः परः वज्रहस्तो महाकायश्चण्डश्च प्रलयान्तकः भूमिकम्पो नीलकण्ठो विष्णुश्च कुलपालकः मुण्डमालः कामबालः क्रोधो वै पिङ्गलेक्षणः उग्ररूपो धरापालः कुटिलो मन्त्रनायकः रुद्रपितामहाख्यश्च व्युन्मतो बटुकनायकः शङ्करो भूतवेतालस्त्री नेतस्त्रीपुरान्तकः वरदः पर्वतावासः
कपालः शशिभूषणः हस्तिचर्माम्बरंधरो योगिशो ब्रह्मराक्षसः सर्वज्ञः सर्वदेवेशः सर्वभूतहृदि स्थितः भीषणाख्यो भयहरः सर्वज्ञाख्यस्तथैव च कालाग्निश्च महारौद्रो दक्षिणो मुखरो स्थिरः संहारश्चातिरिक्तांगः कालाग्निश्च प्रियंकरः घोरनादो विशालाक्षो योगिशो दक्ष संस्थितः चतुष्षष्टिरूप दृग्देवो भैरवः स सदावतुः असीतांगो विशालाक्षो मार्तंडो मोदकप्रियः स्वच्छंदो विघ्नसंतुष्टः खेचरः स चराचरः रुरुश्चिक्रोडद्रष्टश्च तथैव च जटाधरः विश्वरूपो विरूपाक्षो नानारूपधरः परः वज्रहस्तो महाकायश्चण्डश्च प्रलयान्तकः भूमिकम्पो नीलकण्ठो विष्णुश्च कुलपालकः मुण्डमालः कामपालः क्रोधो वै पिङ्गलेक्षणः उग्ररूपो धरापालः कुटिलो मन्त्रनायकः रुद्रपितामहाख्यश्च व्युन्मतो बटुकनायकः शङ्करो भूतवेतालस्त्री नेतस्त्रीपुरान्तकः वरदः पर्वतावासः कपालः शशिभूषणः हस्तिचर्माम्बरंधरो योगिशो ब्रह्मराक्षसः सर्वज्ञः सर्वदेवेशः सर्वभूतहृदि स्थितः भीषणाख्यो भयहरः सर्वज्ञाख्यस्तथैव च कालाग्निश्च महारौद्रो दक्षिणो मुखरो स्थिरः संहारश्चातिरिक्तांगः कालाग्निश्च प्रियंकरः घोरनादो विशालाक्षो योगिशो दक्ष संस्थितः चतुष्षष्टिरूप दृग्देवो भैरवः स सदावतुः असीतांगो विशालाक्षो मार्तंडो मोदकप्रियः स्वच्छंदो विघ्नसंतुष्टः खेचरः स चराचरः रुरुश्चिक्रोडद्रष्टश्च तथैव च जटाधरः विश्वरूपो विरूपाक्षो नानारूपधरः परः वज्रहस्तो महाकायश्चण्डश्च प्रलयान्तकः भूमिकम्पो नीलकण्ठो विष्णुश्च कुलपालकः मुण्डमालः कामपालः क्रोधो वै पिङ्गलेक्षणः उग्ररूपो धरापालः कुटिलो मन्त्रनायकः रुद्रपितामहाख्यश्च व्युन्मतो बटुकनायकः शङ्करो भूतवेतालस्त्री नेतस्त्रीपुरान्तकः वरदः पर्वतावासः कपालः शशिभूषणः हस्तिचर्माम्बरंधरो योगिशो ब्रह्मराक्षसः सर्वज्ञः सर्वदेवेशः सर्वभूतहृदि स्थितः भीषणाख्यो भयहरः सर्वज्ञाख्यस्तथैव च कालाग्निश्च महारौद्रो दक्षिणो मुखरो स्थिरः संहारश्चातिरिक्तांगः कालाग्निश्च प्रियंकरः घोरनादो विशालाक्षो योगिशो दक्ष संस्थितः चतुष्षष्टिरूप दृग्देवो भैरवः स सदावतुः असीतांगो विशालाक्षो मार्तंडो मोदकप्रियः स्वच्छंदो विघ्नसंतुष्टः खेचरः स चराचरः रुरुश्चिक्रोडद्रष्टश्च तथैव च जटाधरः विश्वरूपो विरूपाक्षो नानारूपधरः परः वज्रहस्तो महाकायश्चण्डश्च प्रलयान्तकः भूमिकम्पो नीलकण्ठो विष्णुश्च कुलपालकः मुण्डमालः कामपालः क्रोधो वै पिङ्गलेक्षणः उग्ररूपो धरापालः कुटिलो मन्त्रनायकः रुद्रपितामहाख्यश्च व्युन्मतो बटुकनायकः शङ्करो भूतवेतालस्त्री नेतस्त्रीपुरान्तकः वरदः पर्वतावासः कपालः शशिभूषणः हस्तिचर्माम्बरंधरो योगिशो ब्रह्मराक्षसः सर्वज्ञः सर्वदेवेशः सर्वभूतहृदि स्थितः भीषणाख्यो भयहरः सर्वज्ञाख्यस्तथैव च कालाग्निश्च महारौद्रो दक्षिणो मुखरो स्थिरः संहारश्चातिरिक्तांगः कालाग्निश्च प्रियंकरः घोरनादो विशालाक्षो योगिशो दक्ष संस्थितः चतुष्षष्टिरूप दृग्देवो भैरवः स सदावतुः असीतांगो विशालाक्षो मार्तंडो मोदकप्रियः स्वच्छंदो विघ्नसंतुष्टः खेचरः स चराचरः रुरुश्चिक्रोडद्रष्टश्च तथैव च जटाधरः
विश्वरूपो विरूपाक्षो नानारूपधरः परः। वज्रहस्तो महाकायश्चण्डश्च प्रलयान्तकः भूमिकम्पो नीलकण्ठो विष्णुश्च कुलपालकः मुण्डमालः कामबालः क्रोधो वै पिङ्गलेक्षणः उग्ररूपो धरापालः कुटिलो मन्त्रनायकः रुद्रपितामहाख्यश्च व्युन्मतो बटुकनायकः शङ्करो भूतवेतालस्त्री नेतस्त्रीपुरान्तकः वरदः पर्वतावासः कपालः शशिभूषणः हस्तिचर्माम्बरंधरो योगिशो ब्रह्मराक्षसः सर्वज्ञः सर्वदेवेशः सर्वभूतहृदि स्थितः भीषणाख्यो भयहरः सर्वज्ञाख्यस्तथैव च कालाग्निश्च महारौद्रो दक्षिणो मुखरो स्थिरः संहारश्चातिरिक्ताङ्गः कालाग्निश्च प्रियङ्करः घोरनादो विशालाक्षो योगिशो दक्षसंस्थितः चतुष्षष्टिरूपधृग्देवो भैरवः स सदावतुः असीताङ्गो विशालाक्षो मार्तण्डो मोदकप्रियः स्वच्छन्दो विघ्नसन्तुष्टः खेचरः स चराचरः रुरुश्चिक्रोडद्रष्टश्च तथैव च जटाधरः विश्वरूपो विरूपाक्षो नानारूपधरः परः। वज्रहस्तो महाकायश्चण्डश्च प्रलयान्तकः भूमिकम्पो नीलकण्ठो विष्णुश्च कुलपालकः मुण्डमालः कामबालः क्रोधो वै पिङ्गलेक्षणः उग्ररूपो धरापालः कुटिलो मन्त्रनायकः रुद्रपितामहाख्यश्च व्युन्मतो बटुकनायकः शङ्करो भूतवेतालस्त्री नेतस्त्रीपुरान्तकः वरदः पर्वतावासः कपालः शशिभूषणः हस्तिचर्माम्बरंधरो योगिशो ब्रह्मराक्षसः सर्वज्ञः सर्वदेवेशः सर्वभूतहृदि स्थितः भीषणाख्यो भयहरः सर्वज्ञाख्यस्तथैव च कालाग्निश्च महारौद्रो दक्षिणो मुखरो स्थिरः संहारश्चातिरिक्ताङ्गः कालाग्निश्च प्रियङ्करः घोरनादो विशालाक्षो योगिशो दक्षसंस्थितः चतुष्षष्टिरूपधृग्देवो भैरवः स सदावतुः असीताङ्गो विशालाक्षो मार्तण्डो मोदकप्रियः स्वच्छन्दो विघ्नसन्तुष्टः खेचरः स चराचरः रुरुश्चिक्रोडद्रष्टश्च तथैव च जटाधरः विश्वरूपो विरूपाक्षो नानारूपधरः परः। वज्रहस्तो महाकायश्चण्डश्च प्रलयान्तकः भूमिकम्पो नीलकण्ठो विष्णुश्च कुलपालकः मुण्डमालः कामबालः क्रोधो वै पिङ्गलेक्षणः उग्ररूपो धरापालः कुटिलो मन्त्रनायकः रुद्रपितामहाख्यश्च व्युन्मतो बटुकनायकः शङ्करो भूतवेतालस्त्री नेतस्त्रीपुरान्तकः वरदः पर्वतावासः कपालः शशिभूषणः हस्तिचर्माम्बरंधरो योगिशो ब्रह्मराक्षसः सर्वज्ञः सर्वदेवेशः सर्वभूतहृदि स्थितः भीषणाख्यो भयहरः सर्वज्ञाख्यस्तथैव च कालाग्निश्च महारौद्रो दक्षिणो मुखरो स्थिरः संहारश्चातिरिक्ताङ्गः कालाग्निश्च प्रियङ्करः घोरनादो विशालाक्षो योगिशो दक्षसंस्थितः चतुष्षष्टिरूपधृग्देवो भैरवः स सदावतुः असीताङ्गो विशालाक्षो मार्तण्डो मोदकप्रियः स्वच्छन्दो विघ्नसन्तुष्टः खेचरः स चराचरः रुरुश्चिक्रोडद्रष्टश्च तथैव च जटाधरः विश्वरूपो विरूपाक्षो नानारूपधरः परः। वज्रहस्तो महाकायश्चण्डश्च प्रलयान्तकः भूमिकम्पो नीलकण्ठो विष्णुश्च कुलपालकः मुण्डमालः कामबालः क्रोधो वै पिङ्गलेक्षणः उग्ररूपो धरापालः कुटिलो मन्त्रनायकः रुद्रपितामहाख्यश्च व्युन्मतो बटुकनायकः शङ्करो भूतवेतालस्त्री नेतस्त्रीपुरान्तकः वरदः पर्वतावासः कपालः शशिभूषणः हस्तिचर्माम्बरंधरो योगिशो ब्रह्मराक्षसः सर्वज्ञः सर्वदेवेशः सर्वभूतहृदि स्थितः भीषणाख्यो भयहरः
सर्वज्ञाख्यस्तथैव च कालाग्निश्च महारौद्रो दक्षिणो मुखरो स्थिरः संहारश्चातिरिक्तांगः कालाग्निश्च प्रियंकरः घोरनादो विशालाक्षो योगिशो दक्ष संस्थितः चतुष्षष्टिरूप दृग्देवो भैरवः स सदावतुः।